सर्वेभ्यः राम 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 प्रारभामहे। सर्वेभ्यः अष्टाध्यायी सूत्रार्थ प्रवेशः इति पाठे स्वागतम्। अथ मंगलश्लोकाः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अस्तु, इदानीं व्याकरणशास्त्रस्य प्रवेशार्थम् अथवा अष्टाध्यायी सूत्रार्थ प्रवेशार्थं कानिचन अन्यानि सूत्राणि अध्येतव्यानि भवन्ति। तेषाम् अध्ययनेन सूत्रार्थप्रवेशे सौकर्यं भवति। आदौ इत्संज्ञा प्रकरणम्, इत्तिति संज्ञा विधीयते, तमधिकृत्य एकं प्रकरणं वर्तते। आदौ तं प्रकरणम् अथवा तत् प्रकरणं पश्यामः। उपदेशे जनुनासिक इति एकं सूत्रं वर्तते। उपदेशे जनुनासिक इत् कुत्र अस्ति इदं सूत्रम् इति चेत् प्रथमाध्यायस्य तृतीयपादस्य द्वितीयं सूत्रमिदम्। प्रथमाध्यायस्य तृतीयपादस्य द्वितीयं सूत्रम् इत्संज्ञां शास्ति। उपदेशे अच् अनुनासिक इत् इदं सूत्रं गतकक्षायां दृष्टमेकवारं। तस्य एकवारम् आवर्तनं कुर्मः। अत्र यथा अस्माकं क्रमः वर्तते, आदौ तावत् पदस्य विभागः करणीयः। उपदेशे सूत्रे तत्र पदविभागः कर्तव्यः। उपदेशे इति एकं पदम्, अच् इति द्वितीयं पदम्, अनुनासिकः इत् इति एवं पदविभागः कृतः। कृते पदविभागे किं द्रष्टव्यं? विभक्तिः का? उपदेशे इति पदे का विभक्तिः इति चेत् अत्र सप्तमी विभक्तिः एकवचनम्, अच् इति प्रथमा विभक्तिः एकवचनम्, अनुनासिकः अत्रापि प्रथमा विभक्तिः एकवचनम्, इत्तिति पुनः प्रथमा विभक्तिः एकवचनम्। एवं एतेषां पदानां इयं विभक्तेः व्यवस्था अस्ति इति अस्माभिः दृष्टम्। इदानीम् उपदेशे अच् अनुनासिकः इत्, येषु अच् अनुनासिकः इत् इति तत्र समाना विभक्तिः, समानं च वचनम्। एवं स्थिते अत्र विशेष्यविशेषणभावः कर्तव्यः। किं विशेषणं किञ्च विशेष्यम् इति चेत् अत्र अच् इति विशेष्यम्, अनुनासिकः इति तस्य विशेषणम्। उपदेशे इति पदस्य कः अर्थः? मुनित्रज उक्ते वचने। अच् इत्युक्ते स्वराः, अनुनासिकः इति तेषां गुणः। अनुनासिकः इत्युक्ते नासिकया सह उच्चार्यमाणः यः वर्णः सः अनुनासिकः भवति। अनुनासिकः इदानीं कः इति चेत् नासिकया उच्चार्यमाणः स्वरः अथवा अज्वर्णः इति अर्थः। एवं च अनुनासिकः इति अच् इति पदस्य विशेषणम्। इत् इति किम् इति चेत् इत् इति विधायकम्, इत् इति विधानम्। एतेषाम् अनुनासिक अचाम् इत् इति संज्ञा भवति इति सूत्रार्थः। अन्वयः कथं भवति? उपदेशे अनुनासिकः अच्, अत्र विशेषणस्य पूर्वं प्रयोगः। उपदेशे अनुनासिकः अच् इत्, अत्र एकं क्रियापदं योजनीयं, तेन वाक्यं पूर्णं भवति। सूत्रार्थे मुनित्रज उक्ते वचने अनुनासिकः स्वरः, स्वरः अत्र अच् वर्णः, इत् इति संज्ञकः भवति, इत्संज्ञः भवति। अनुनासिकः इत्संज्ञः स्यात् इति सूत्रार्थः। अस्य उदाहरणानि दृष्टानि।
एध इति धातुपाठे एध इति शब्दः वर्तते। एध इति धातोः प्रयोगः सूत्रकारेण कृतो वर्तते। तत्र एध इत्यत्र धकारोत्तरः अकारः सः अनुनासिकसंज्ञः अस्ति, अनुनासिकगुणयुक्तः अस्ति। अतः तस्य अनेन सूत्रेण उपदेशे अनुनासिकः अच् इत् भवति, इत् स्यात्। इत्संज्ञायां सत्याम् इति संज्ञाकरणस्य किं प्रयोजनम् इति चेत् तस्य लोपः स्यात् इति कृत्वा तस्य लोपः विधीयते। इत्युक्ते एध इत्यत्र धकारोत्तरः सानुनासिकः अकारः किं भवति? लुप्यते। एध अ ते तस्य प्रयोगे कर्तव्ये एधते इति रूपं भवति। एध अ ते इत्यत्र अकायम् अकारः सानुनासिकः न, अत्र क्रियापदस्य मध्ये प्रत्ययस्य अयम् अकारः। वस्तुतः योऽयम् एध इत्यत्र धकारोत्तर अकारः सः लुप्तः, तस्य लोपः इति सूत्रेण। अवगतं वा? अस्तु। अग्रे प्रत्ययः सु, तस्य सु इति अनुनासिकः उकारः, तस्य उकारस्य अनुनासिकस्य इत्तिति संज्ञा भवति। तस्य इत्संज्ञायां सत्यां तस्य लोपः इति स उकारः लुप्यते। राम इति प्रातिपदिकात् स इति प्रत्ययः तस्य सकारस्य विसर्जनीयः अथवा विसर्गः। एवं राम स इति रामः। अत्र उकारः अनुनासिकः आसीत्, स उकारः अनुनासिकः अस्ति इति कारणेन तस्य उपदेशे अच् अनुनासिकः इत् इति इत्संज्ञा भवति। तस्य इत्संज्ञायां सत्यां लोपः इति। अनन्तरं सूत्रं हलन्त्यम्। इदं तस्य अनन्तरं विद्यमानं सूत्रम्। उपदेशे अच् अनुनासिक इत् इति सूत्रस्य अनन्तरम् इदं सूत्रं विद्यते। हलन्त्यम् अत्र किं किम् अनुवर्तते इति चेत् उपदेशे अच् अनुनासिकः इत् इति सूत्रात् उपदेशे इति पदम् अनुवर्तते, इत् इति पदं च अनुवर्तते। एतत् पदद्वयम् अत्र अनुवर्तते इति तस्य वर्णः रक्तः निर्दिश्यते। इत्युक्ते अस्मात् सूत्रात् इदम् अथवा एतत् पदद्वयम् अस्मिन् सूत्रे हलन्त्यम् इति सूत्रे अनुवर्तेते इति सूचयितुम्। इदानीं पदविभागः कथं? हल् अन्त्यम् उपदेशे इत्। हल् इत्युक्ते प्रथमाविभक्तिः एकवचनम्, अन्त्यं प्रथमाविभक्तिः एकवचनम्, उपदेशे सप्तमी एकवचनम्, इत् इति प्रथमा एकवचनम्। इदानीं यथा पूर्वसूत्रे अनुनासिकः अच् इति अनयोः मध्ये परस्परं विशेष्यविशेषणभावः यथा दृष्टः, एवम् अत्रापि हल् अन्त्यम् अनयोर्मध्ये अपि विशेष्यविशेषणभावः द्रष्टव्यः। तेन कीदृशः हल्? हल् इत्युक्ते व्यञ्जनानि हकारादारभ्य लकारपर्यन्तं, हयवरट् इत्यारभ्य शशसर् हल् इति हकारपर्यन्तं ये वर्णाः उपदिष्टाः तेषां हल् इति संज्ञा। तेषां हल् वर्णानां किं भवति? इत्संज्ञा भवति। कदा अथवा कुत्र स्थितानां वर्णानां भवति इति चेत् अन्त्यम् इत्युक्ते अन्ते भवम्, अन्ते विद्यमानम्। उपदेशे मुनित्रय उक्ते वचने अन्ते विद्यमानं हल् तस्य इत् इति संज्ञा भवति, इत्संज्ञा। अन्वयः कथं भवति? उपदेशे अन्त्यं हल् इत्युक्ते विशेषणस्य पूर्वं प्रयोगः। उपदेशे अन्त्यं हल् इत् स्यात्। सूत्रार्थः इदानीं मुनित्रय उक्ते वचने अन्तिमः व्यञ्जनवर्णः इत्संज्ञको भवति, इत्संज्ञः स्यात् इति सूत्रार्थः इदानीं सुलभः। उपदेशे अच् अनुनासिकः इत् इति सूत्रात् उपदेशे इत् इति पदद्वयम् अनुवर्त्य उपदेशे अन्त्यं हल् इत् स्यात् इति सुलभः सूत्रार्थः इदानीं वक्तुं शक्यते। अस्य उपयोगः कुत्र भवति इति चेत् ऐ उण् इति प्रत्याहारसूत्रम्। अत्र मुनित्रय उक्तं वचनम् इदं सूत्रम् अ इ उण् इति। अत्र अन्त्ये विद्यमानं किम् इति चेत् इदं व्यञ्जनं हल् वर्णम् अथवा हल् वर्णः। तस्य हल् वर्णस्य किं भवति? इत् इति संज्ञा भवति।
इत्संज्ञायां सत्यां तस्य लोपः इति लोपः भवति। इदानीं अ इ उ इति एतेषामेव ग्रहणं भवति। उदाहरणार्थम् अच् इति प्रत्याहारः, तस्मिन् प्रत्याहारे चकारः अथवा क्षम्यतां नकारः अ इ उण् ऋल् ऋक् ए ओङ् ऐ औच् इति सूत्राणि। एषु सूत्रेषु अन्तिमस्य व्यञ्जनस्य इत्संज्ञा भवति। इत्संज्ञायां सत्यां तस्य लोपः भवति। अतः अच् इति स्वरेषु अथवा अज्वर्णेषु अच् प्रत्याहारे व्यञ्जनानां ग्रहणं नास्ति। नकारस्य, ककारस्य, ङकारस्य अथवा चकारस्य च ग्रहणं न भवति। कुतः इति चेत् इत्संज्ञायां तस्य लोपः इति लोपो भवति तस्य। अतः एवं सुप् इति विभक्तिः, नी ओस् सुप् इति सप्तमी विभक्तिः, तत्र बहुवचनं। सुप् इति प्रत्ययः, अस्य प्रत्ययस्य अन्तिमो वर्णः पकारः। अयं पकारः व्यञ्जनम्। अस्य व्यञ्जनस्य अथवा हल् वर्णस्य किं भवति? उपदेशे अन्त्यं हल् इत् स्यात् इति इत्संज्ञायां सत्यां तस्य लोपः इति लोपः भवति। तेन रमा च सप्तमी विभक्तिः बहुवचनं सु, रमासु इति स्थिते रमासु इति उदाहरणं भवति। अवगतं वा? इदानीं तस्य लोपः इति अस्य प्रकरणस्य अन्तिमं सूत्रम्। उपदेशे अच् अनुनासिकः इत् हलन्त्यं, तदुपरि अन्यानि अपि सूत्राणि सन्ति। न विभक्तौ तु स्माः, आदङि टुडवः, शः प्रत्ययस्य चुटु लशक्वतद्धिते इति। परन्तु तेषां सूत्राणाम् इदानीम् उपयोगः नास्ति। यदा तस्य प्रसङ्गः भवति तदा तं व्याख्यास्यामः। अतः इदानीं तावत् सूत्रार्थप्रवेशार्थं यत् सूत्रम् अपेक्षितं तस्य पाठः। अतः तस्य लोपः इति अस्य इत्संज्ञकस्य किं भवति? यदा इत्संज्ञा भवति, इत्संज्ञायां सत्याम् अग्रे किं, तस्य किं प्रयोजनं, किं वा कर्तव्यम् इति चेत् तस्य लोपः इति एकं सूत्रम्। इदं कुत्र अस्ति? तस्मिन्नेव पादे नवमं सूत्रम्। प्रथमाध्यायस्य तृतीयपादस्य नवमं सूत्रम्। तस्य उपदेशे अच् अनुनासिक इत् इति सूत्रात् इत् इति पदम् अनुवर्तते। येषु सर्वेषु इदं पदम् अनुवर्त्य तस्य लोपः इत्यत्र विरामं प्राप्यते। तस्य किं भवति? तस्य पदविभागः, तस्य इति एकं पदम्, अनन्तरं लोपः इति द्वितीयं पदं। तस्य लोपः अनुवर्त्यमानं पदं किं? तस्य इत् इति पदम् अनुवर्तते। इदानीं तस्य इत् लोपः, तस्य इत् लोपः इति विभक्तेः जिज्ञासायां का विभक्तिः तस्य इति चेत् तत् शब्दस्य षष्ठी विभक्तिः एकवचनं तस्य, अनन्तरं लोपः प्रथमा विभक्तिः एकवचनम्, इत् इति प्रथमा विभक्तिः एकवचनम्। इद् लोपः अथवा इत् तस्य लोपः। किं विशिष्टः लोपः? इद् लोपः। एवं कर्तुं तत्र सम्भवः नास्ति। अतः किञ्चित् परिवर्तनं कर्तव्यं। तस्य कस्य? पूर्वोक्तस्य। पूर्वोक्तं किम् इति चेत् इत्संज्ञा उक्ता वर्तते। इदं प्रकरणं उपदेशे अच् अनुनासिकः इत् इति सूत्रात् आरभ्य अत्र इत् इति इत्संज्ञायाः विधानं कृतं। तस्य इति शब्देन इदानीं कस्य ग्रहणं कर्तव्यम्? इत् इति पदस्य ग्रहणं कर्तव्यम्। इत्युक्ते इत् इति पदम् अत्र प्रथमाविभक्त्यन्तम् अस्ति, परन्तु तस्य इति पदेन षष्ठीविभक्त्यन्तेन तस्य पदेन इदानीम् इत् इति पदमपि परिवर्तितं भवति। तस्य लोपः भवति। लोपो नाम अश्रवणं। तस्य कस्य लोपः अथवा तस्य कस्य अश्रवणम् इति चेत् इत्संज्ञाशब्दः तस्य इत्यनेन इतः अथवा इत्संज्ञकस्य लोपः इति वक्तव्यम्। इति संज्ञाशब्दः, एषः शब्दः तस्य इति शब्देन विशेष्यते। अतः तस्य इति विशेषणम्, इत्तिति विशेष्यम्। अरे, षष्ठी विभक्तिः एकं पदं, प्रथमा विभक्तिः द्वितीयम्, अनयोर्मध्ये भिन्नविभक्त्यन्तानां विशेष्यविशेषणभावः न भवति इति चेत् अत्र किञ्चित् परिवर्तनं कर्तव्यं। कथम् इति चेत् तस्य इति षष्ठ्यन्तं पदं
तदनुसारेण इत्तिति पदमपि षष्ठ्यन्तं परिवर्तनीयं। तेन इत्तिति पदस्य षष्ठी विभक्तिः का भवति इति चेत् इतः इति भवति। इतः इति स्वीकरणीयम्। एषः शब्दः तस्य इति शब्देन विशेष्यते, इत्तिति शब्दः तस्य इति शब्देन विशेष्यते। तेन किं भवति? इत्तिति पदं परिवर्तितं षष्ठ्यन्तं भवति, इतः लोपः इति रूपः। इदानीम् अन्वयः कथम् इति चेत् तस्य इतः लोपः स्यात् इति। सूत्रार्थः कथं भवति इदानीम्? उपदेशे अच् अनुनासिक इत् इत्यादिभिः विहितस्य इतः इत्युक्ते इत्संज्ञकस्य लोपः स्यात्। लोपो नाम अश्रवणं, तस्य श्रवणं न भवति। अतः पूर्वम् आसीत्, इदानीं तस्य श्रवणं नास्ति इत्यर्थः। तस्य लोपो भवति इति। एतत् अस्य सूत्रस्यापि उदाहरणानि पूर्वं दृष्टानि, पुनः परिशीलयामः। अयवुण् इत्यत्र नकारस्य इत्संज्ञा विहिता वर्तते। सूत्रं हलन्त्यम् इति सूत्रम्। तस्मात् सूत्रात् हलन्त्यम् इति सूत्रात् नकारस्य इत्संज्ञा विहिता वर्तते। अन्तिमस्य व्यञ्जनस्य नकारस्य इत्तिति संज्ञा भवति इति उक्तम्। तस्य इतः लोपः स्यात्। इतः लोपः नाम इत्संज्ञकस्य लोपः। इत्संज्ञा कस्य अस्ति इति चेत् नकारस्य अस्ति। तस्य नकारस्य, अत्र अयवुण् इति नकारस्य इत्संज्ञा अस्ति, अतः तस्य लोपः भवति इति उच्यते। तेन किम् अवशिष्यते? लोपो नाम अश्रवणम्। अतः अ इ उ इति त्रयाणां वर्णानाम् एव श्रवणं भवति, नकारस्य श्रवणं न भवति। कुतः? लोपो भवति इति कारणात्। एवमेव एध इत्यत्र धकारोत्तर अकारस्य अनुनासिकस्य उपदेशे अच् अनुनासिक इत् इति सूत्रेण तत्र इत्संज्ञा विहिता वर्तते। अनुनासिक अकारस्य इत्संज्ञा। तस्य इत्संज्ञकस्य अकारस्य किं भवति? तस्य अकारस्य इतः इत्संज्ञकस्य लोपो भवति। सूत्रं तस्य लोपः इति। अतः किम् अवशिष्यते? एध् इति अवशिष्यते। तस्य अन्यैः अथवा अन्याभ्यां प्रत्ययाभ्यां योगे एधते इति रूपं भवति। एवमेव ऋलृक् इति सूत्रं। ऋलृक् इति सूत्रे ककारस्य अन्तिमे अथवा अन्ते विद्यमानस्य ककारस्य व्यञ्जनस्य किं भवति? हलन्त्यम् इति सूत्रेण इत्संज्ञा भवति। इत्संज्ञकस्य ककारस्य किं स्यात्? तस्य लोपः इति ककारस्य लोपः स्यात्। अतः यत्र यत्र ऋलृक् इति सूत्रस्य श्रवणं भवति तत्र ककारं विहाय अत्र ककारस्य प्रदर्शनं कृतं, परन्तु ग्रहणेषु उदाहरणार्थं अच् प्रत्याहारे अ इ उ ऋलृ ए ओ ऐ औ इति व्यञ्जनानि विहाय, अन्तिमं व्यञ्जनं विहाय केवलस्य स्वराणामेव ग्रहणं कर्तव्यं। कुतः? येषु विद्यमानानाम् अथवा येषु सूत्रेषु विद्यमानानां व्यञ्जनानाम् इत्संज्ञा भवति। इत्संज्ञायां सत्यां तस्य लोपः इति लोपेन अदर्शनं भवति, अश्रवणं भवति इति। एवमेव स्पर्ध इति धातुः। स्पर्धसङ्घर्षे इति धातोरर्थः। अस्य धकारोत्तर अकारस्य उपदेशे अच् अनुनासिक इति सूत्रेण इत्संज्ञा भवति। तस्य इत्संज्ञकस्य अकारस्य लोपोपि भवति, इतः लोपः। स्पर्ध इति धातुरवशिष्यते। तस्य अकारेण ते इति प्रत्ययेन च योगे स्पर्धते इति रूपम्। स्पर्धते, स्पर्धेते, स्पर्धन्ते। अत्र अकारस्य उपदेशे अच् अनुनासिक इति सूत्रेण इत्संज्ञा भवति। तस्य लोपः इति लोपः भवति। अग्रे यदा वयं शास्त्रे अग्रे सरामः तत्र अस्य केन सूत्रेण लोपः इति पृच्छ्यते। अकारस्य लोपः कथम् इति चेत् सर्वे तस्य लोपः इति वदन्ति, परन्तु तस्य इत्संज्ञा केन, तस्य लोपः केन इति प्रश्नस्य आशयः। अग्रे यदा वयं शास्त्रस्य मध्ये प्रवेशं कुर्मः
अथवा मध्ये भवामः तदा स्पर्ध इत्यत्र अकारः कथं लुप्यते इति चेत् तस्य लोपः इति लुप्यते इति न वक्तव्यम्। सर्वे अत्र सम्प्रदायः कथम् इति चेत् उपदेशे च अनुनासिक इति संज्ञा, तस्मात् लोपः इति वक्तव्यं भवति। भवतु अग्रे। इदानीम् अन्यत् सूत्रम् इत्संज्ञाप्रकरणम् अत्र समाप्तम्। इत्संज्ञाम् उपयुज्य अन्यदेकं सूत्रमस्ति आदिरन्त्येन सहेता इति। प्रत्याहारनिर्माणं करोति इदं सूत्रं। प्रत्याहारस्य कुत्र कुत्र प्रयोगः इति चेत् सूत्रेषु बहुत्र प्रयोगः। किमर्थम् अस्य प्रत्याहारस्य प्रयोगः इति चेत् सूत्रं लघु स्यात् इति पाणिनेः नियमः वर्तते। सूत्रं लम्बं दीर्घं न स्यात्, सूत्रं लघु स्यात्, लघुरूपं सूत्रं स्यात्। अतः तत्र अब्रिवेशन् इत्येवं स्यात् इति कृत्वा सूत्रकारः प्रत्याहारस्य निर्माणं करोति। तदर्थम् आदौ इत्संज्ञां करोति। इत्संज्ञाप्रकरणं कृत्वा इदानीम् आदिरन्त्येन सहेता इति एकं सूत्रं करोति। अस्य महत् स्थानमस्ति अस्मिन् शास्त्रे। पदविभागः कथं भवति? आदिरन्त्येन सहेता इति सूत्रम्। आदौ आदिः इति एकं पदम्, अन्त्येन इति द्वितीयं पदं, सह इति तृतीयं पदम्, इता इति चतुर्थं पदम्। आदिः अन्त्येन सह इता इति एवं पदविभागः। आदिः अन्त्येन सह इता, अत्र का विभक्तिः इति चेत् आदौ आदिः इति प्रथमा विभक्तिः एकवचनम्, अन्त्येन इत्यत्र तृतीया विभक्तिः एकवचनं, सह इति तु अव्ययम्, इता इत्तिति पदम् इदानीं श्रुतमस्माभिः। इत्तिति इत्संज्ञा। उपदेशे अच अनुनासिकः इत्, तस्य इत्तिति शब्दस्य तृतीया विभक्तिः एकवचनम् इता। आदिः अन्त्येन सह इता। इदानीम् आदिः इत्यस्य कः अर्थः? आदिमवर्णः इत्यर्थः। आदिमवर्णः अन्त्येन, अन्त्येन नाम अन्तिमवर्णेन। इदानीम् अन्त्येन इति तृतीया विभक्तिः, इता इत्यपि तृतीया विभक्तिः। अन्त्येन इता। यत्र यत्र सह शब्दः प्रयुज्यते तत्र तृतीया विभक्तेः प्रयोगः कर्तव्यः इति नियमः वर्तते। रामेण सह लक्ष्मणः आगच्छति, पित्रा सह पुत्रः पठति, एवं तत्र तृतीया विभक्तेः प्रयोगः कर्तव्यः इति। अत्रापि सह इति पदप्रयोगे अन्त्येन इता इति तृतीया विभक्त्यन्तानां पदानां तत्र अत्र प्रयोगः अस्ति। अन्त्येन नाम अन्तिमवर्णेन। इदम् अन्त्येन इति कस्य विशेषणम् इति चेत् इता इत्यस्य विशेषणम्। आदिः इता सह, कीदृशेन इता सह इति चेत् अन्त्येन इता सह, अन्ते विद्यमानेन इता इत्वर्णेन सह आदिः। अयम् आदिः इत्संज्ञकवर्णेन सह इति अर्थः। अयम् इत्संज्ञकः, इत्संज्ञा तावत् बहूनां कृतं। कीदृशस्य इत्संज्ञकस्य इति चेत् अन्ते विद्यमानस्य, इत्युक्ते हलन्त्यं सूत्रेण यस्य इत्संज्ञा भवति तादृशाणाम् इत्यर्थः। अन्त्येन इता सह इति अर्थः। सह नाम सहितः, इता इद्वर्णेन। अन्वयः कथं भवति? अन्त्येन इता सह आदिः गृह्यते, आदिर्भवति। आदिः कथं भवति इति चेत् अन्त्य इत्संज्ञकवर्णेन सह भवति। सूत्रार्थः कथम्? अन्त्येन इता सह आदिः मध्ये पतितानां वर्णानां ग्राहको भवति, अथवा मध्ये पतिताः ये वर्णाः सन्ति ते अपि गृह्यन्ते इति। इदम् अयं तावत् सूत्रार्थः। अन्त्येन इता सह आदिः किं भवति? तस्य मध्यपतितानां वर्णानां च ग्राहको भवति इति। इदानीम् उदाहरणेषु पश्यन्तु। अत्र आदिः अकारः, अन्तिमः नकारः, ककारः, ङकारः, चकारः इति एवम् अन्ते विद्यमानानाम् इत्संज्ञकवर्णानाम् अथवा उपस्थितिः कुत्र अस्ति इति चेत् प्रथमसूत्रे अयिवुण् इति नकारः, द्वितीयसूत्रे ऋलृक् इति ककारः, ए ओङ् इति ङकारः,
ऐ औच् इत्यत्र चकारः। आदिमो वर्णः अन्त्येन इतासः गृह्यते इत्युक्ते एवं पश्यन्तु। अन्त्येन अत्र अच् इति प्रत्याहारे किं भवति? अकारादारभ्य अन्तिमो वर्णः कः इत्युक्ते चकारः। अ इ ऊण् ऋलृक् ए ओङ् ऐ औच् इत्यत्र चकारः अन्तिमो वर्णः। अयम् अन्तिमो वर्णः कीदृशः अस्ति इति चेत् इत्संज्ञकः अपि अस्ति। हलन्त्यम् इति सूत्रेण अस्य इत्संज्ञा अस्ति। एवं वा? आदिः अन्त्येन कीदृशेन अन्त्येन? इता अथवा आदिः इतासः। आदिः इतासः कीदृशेन इतासः? अन्त्येन इतासः। क्षम्यताः, अन्त्येन इतासः आदिः किं भवति? स्वस्य मध्ये पतितानां वर्णानां च ग्राहको भवति। इत्युक्ते अच् इति अन्त्येन चकार च वर्णेन इतासः किं भवति? आदिः अकारः। अयम् अकारः अपि च मध्ये पतिताः ये वर्णाः सन्ति इ उ ऋल् ऋ ए ओ ऐ औ एतेषां सर्वेषां ग्राहको भवति। इत्युक्ते यत्र यत्र अच् इति पदं भवति तत्र तत्र एतेषां मध्ये पतितानां वर्णानां ग्रहणं भवति इति। अतः अच् इति प्रत्याहारः तत्र मध्ये पतिताः ये वर्णाः सन्ति ते सर्वे स्वररूपाः सन्ति, स्वरात्मकाः। अच् इत्युक्ते स्वराः। अवगतं वा? आदिः अन्त्येन इतासः इति सूत्रम्। अन्त्येन इतासः आदिः मध्ये पतितानां सर्वेषां ग्राहको भवति। तर्हि मध्ये अन्येपि ये वर्णाः सन्ति णकार ककार ङकाराः तेषां ग्रहणमपि अच् प्रत्याहारे न भवति वा इति चेत् न भवति। कुतः इति चेत् एतेषां हलन्त्यम् इति सूत्रेण इत्संज्ञा भवति, तस्य लोपः अपि भवति। अतः लोपेन अश्रवणम्, अतः तेषां श्रवणं प्रत्याहारे न भवति। अ इ उ इति एतेषामेव ग्रहणं भवति। नकारस्य ग्रहणं न भवति, ऋलृक् इति ककारस्य ग्रहणं न भवति, ङकारस्य च ग्रहणं भवति, चकारस्य च श्रवणं न भवति। प्रत्याहारनिर्माणार्थम् अच् इति उपयोगः, परन्तु प्रत्याहारे कृते तस्य श्रवणं न भवति। केवलम् अकारादारभ्य औकारपर्यन्तं स्वराणामेव ग्रहणं भवति। एवमेव यदि अग्रे पश्यामः, हयवरट् इति आरभ्य हल् इति लकारपर्यन्तं वर्णाः सन्ति। हयवरट् लण् ञमङणनं जभै घढधश् जबगडदश् ख फ छ ठ थ चटतव् कपै शशसर् हल्। एवं वर्णानां पाठः विद्यते। अत्र आदिः कः इति चेत् हकारः, अन्तिमः वर्णः कः? लकारः। आदिः अयं लकारः, आदिः हकारः, अन्तिमः लकारः। अयं लकारः कीदृशः अस्ति इति चेत् इत्संज्ञकः अस्ति। हलन्त्यम् इति सूत्रेण अस्य लकारस्य इत्संज्ञा भवति। इत्संज्ञा अस्ति, अन्ते अपि अस्ति। एवं वा? अतः आदिः हकारः अन्त्येन लकारेण सह, कीदृशेन लकारेण? इत्संज्ञकलकारेण, इत्संज्ञकेन सह किं भवति? स्वस्य नाम आदेः मध्ये विद्यमानानां वर्णानां च ग्राहको भवति। तेन हल् इति प्रत्याहारे सति किं भवति? हकारादारभ्य ह य व र ल ञ म ङ ण न जभै जभ क्षम्यतां जभ घढध जबगडद ख फ छ ठ त चटत कप शशस ह इति एतेषां वर्णानां ग्राहको भवति हल् इति प्रत्याहारेण। आदिवर्णः अन्तिम इत्संज्ञकवर्णेन सह किं भवति? योजयित्वा मध्ये पतितानां वर्णानां स्वस्य च नाम आदेः च ग्रहणं भवति, कारयति। अतः यत्र यत्र एवमेव एकम् अन्यद् उदाहरणं यच्छामि। सु औजस् अम् औक्षस् ताभ्याम्भिस् ङेभ्याम्भ्यस् ङसिभ्याम्भ्यस् ङस् ओसां ङी ओसुप् इति सूत्राणि प्रत्ययाः विहिताः सन्ति। येषु आदिमः सु, अन्तिमः सुप्। प्रथमा विभक्तेः एकवचनं सु, सप्तमी विभक्तेः बहुवचनं सुप्। अत्र सु इति आरभ्य
अन्तिमः पकारः कः? अन्तिमः प्रत्ययः सुप्। अत्र अन्तिमो वर्णः पकारः। अत्र पकारस्य इत्संज्ञा अस्ति हलन्त्यम् इति सूत्रेण। आदिः अन्त्येन इता सह किं भवति? प्रत्याहारं कुर्वन्ति। तेन सुप् इति यत्र यत्र उच्यते तत्सर्वम् एतेषां सर्वेषां प्रत्ययानां ग्रहणं कर्तव्यम्। सुप् इत्युक्ते प्रत्ययाः सु इति आरभ्य सुप् इति पकारपर्यन्तम्। अतः सुबन्तम् इति उच्यते। सुप् अन्तं यस्य, नाम विभक्तिः अन्तं यत्र अस्ति तत् सुबन्तं पदं, तिङ् अन्तं पदम्। अग्रे अग्रे यदा वयं शास्त्रे प्रवेशं प्राप्नुमः तत्र तत्र प्रत्याहाराणाम् अभ्यासः पुनः पुनः भवति। अस्तु, आदिरन्त्येन सहेता हकारादारभ्य लकारपर्यन्तं विद्यमानानां वर्णानां हल् इति संज्ञा, तस्य व्यञ्जनानि। अवगतं वा? अस्तु अस्तु, सूत्रार्थकरणोपयोगिन्यः परिभाषाः। इदानीम् एतावत्पर्यन्तम् उपदेशे अजुनासिक इति आरभ्य तस्य लोपः इति पर्यन्तम् इत्संज्ञाप्रकरणम् एकं दृष्टम् अस्माभिः। द्वितीयं प्रत्याहारनिर्माणं कथं भवति इति तदेकं सूत्रं दृष्टम्। इदानीं काचन परिभाषाः सन्ति। ताः काः इति वयं पश्यामः। सूत्रार्थकरणे एतेषाम् उपयोगः भवति, अथवा एतासां परिभाषाणाम् उपयोगः भवति। कुत्र कुत्र इति चेत् इदम् एकं सूत्रम्, आदिमं सूत्रं। यत्र यत्र सूत्रेषु षष्ठीविभक्तेः श्रवणं भवति तस्य षष्ठीविभक्तेः कः अर्थः स्यात् इत्युक्ते लोके षष्ठीविभक्तेः अर्थाः बहवः सन्ति। उदाहरणार्थं रामः दशरथस्य पुत्रः इति। दशरथस्य पुत्रः इत्यत्र दशरथस्य इति षष्ठीविभक्तिः वर्तते। तस्य षष्ठीविभक्तेः कः अर्थः? दशरथसम्बन्धी रामः। अनयोर्मध्ये सम्बन्धः कः इति चेत् दशरथः पिता अस्ति, रामः पुत्रः अस्ति। अनयोर्मध्ये पुत्रः पिता इति जनकः दशरथः, जन्यः रामः इति जन्यजनकभावः सम्बन्धः इति एवम् उच्यते। मम पुस्तकम् इति उच्यते। तदा मम अन्यत् पुस्तकम् अनयोर्मध्ये सम्बन्धः कः इति चेत् अहं तस्य वस्तुनः स्वामी अस्मि, तत् मम स्वम् अस्ति इति कृत्वा स्वस्वामी भावः इति एवं कृत्वा लोके षष्ठीविभक्तेः अर्थः बहुधा अस्ति, बहुविधः अस्ति। अस्मिन् शास्त्रे इत्युक्ते व्याकरणशास्त्रे षष्ठीविभक्तेः अर्थः कः स्यात् इति शङ्कायाम् इति जिज्ञासायाम् इदं सूत्रं सूत्रकारः आरभति। अस्मिन् शास्त्रे षष्ठी स्थाने योगा इति सूत्रं। पदम् आदौ तावत् वयं पदविभागं कुर्मः। षष्ठी इति एकं पदं, षष्ठी इति एकं पदं, स्थाने योगा इति द्वितीयं पदं। षष्ठी स्थाने योगा। षष्ठी इत्यत्र का विभक्तिः इति चेत् प्रथमा विभक्तिः एकवचनं। षष्ठी इति पदं, तस्य विभक्तिः प्रथमा विभक्तिः एकवचनं। स्थाने योगा प्रथमा विभक्तिः एकवचनं। षष्ठी इत्यस्य कः अर्थः? सूत्रेषु यत्र यत्र षष्ठी विभक्तिर्भवति, सूत्रेषु बहुत्र अस्ति। उदाहरणार्थम् इको यणचि इति एकं सूत्रम्। इकः यण् अचि, इकः इति षष्ठ्यन्तं पदं। तत्र षष्ठी विभक्तेः का अर्थः इति निर्णयम् इदं सूत्रं करोति। यत्र यत्र सूत्रे षष्ठी विभक्तिरुच्चार्यते तत्र स्थाने योगा भवति वा इति चेत् तथा न। किं कर्तव्यम् इति चेत् यत्र सम्बन्धस्य निर्णयः न भवति, यत्र कश्चन सम्बन्धविशेषस्य निर्णयः यदा न भवति तत्र षष्ठीविभक्तेः स्थाने योगा इति अर्थः स्वीकरणीयः। पश्यामः, इतोपि सरलतया पश्यामः। सूत्रेषु षष्ठीविभक्तिः सर्वा षष्ठी इति चेत् न। यया षष्ठ्या सम्बन्धः निश्चितः न भवति सा एव। उदाहरणार्थं यत्र यत्र षष्ठेः क्वचित् अवयविभावसम्बन्धः विशिष्टो भवति। उदाहरणार्थं लघुपधस्य इकः गुणो भवति इति उच्यते।
अथवा अन्तिमात् पूर्वस्य अवयव अवयवी भावसम्बन्धः यत्र यत्र भवति तम् अर्थं विहाय यत्र यत्र षष्ठी विभक्तेः सम्बन्धस्य परिकल्पना कर्तुं शक्यते तम् अर्थं विहाय तत्स्थानं विहाय यत्र कश्चन सम्बन्धविशेषः व्याख्यातुं न शक्यते तेषु स्थलेषु षष्ठी विभक्तेः अयमर्थः भवति इति उच्यते। यया षष्ठ्या सम्बन्धः निश्चितः न भवति, कश्चन सम्बन्धविशेषः निश्चितः न भवति चेत् सा एव गृह्यते। सा षष्ठी किं भवति? स्थाने योगा। स्थानम् इत्यस्य कः अर्थः? प्रसङ्गः। स्थानम् इत्यस्य प्रसङ्गः इत्यपि अर्थः। प्रसङ्गे योगः यस्याः सा स्थाने योगा इत्युक्ते यत्र यत्र षष्ठी विभक्तेः अर्थनिर्णयः न भवति अथवा अर्थनिश्चयः न भवति तदा अथवा तेषु स्थलेषु स्थाने योगः इत्यर्थः कर्तव्यः। स्थाने इति अर्थः कर्तव्यः। षष्ठी स्थाने इति अर्थयुक्ता भवति। षष्ठी शब्दस्य अनन्तरं षष्ठी इत्यस्य स्थाने स्थाने इति पदं योक्तव्यम्। षष्ठी विभक्तेः कः अर्थः इति चेत् स्थाने इकः यण् अचि इति सूत्रम्। इकः यण् अचि इति उक्तम्। इको यणचि। अत्र इकः यण् इक् सम्बन्धी यण्। इक् सम्बन्धी यण् किं भवति? कोऽपि अर्थः अथवा अर्थसम्बन्धविशेषः निश्चयं कर्तुं न शक्नुमः वयम्। इक् यण् अनयोर्मध्ये कः सम्बन्धः? कोऽपि सम्बन्धः नास्ति। तथापि इकः इति सूत्रे षष्ठी विभक्तिर् श्रूयते। अतः किं कर्तव्यम्? इकः स्थाने इति षष्ठी विभक्तेः अनन्तरं स्थाने इति पदं योजनीयम्। तेन अनिर्धारित इत्युक्ते निर्धारणं न जातम् अथवा निश्चयः न जाता। अनिर्धारित अनिश्चित सम्बन्धविशेषा षष्ठी। सम्बन्धानां विशेषः यदा निर्णितः न भवति, निर्धारितो न भवति सम्बन्धविशेषः, जन्यजनकभावः, अवयव अवयवी भावः, एवं स्वस्वामी भावः, पुत्रपुत्री भावः, एवं तत्र सम्बन्धविशेषः यदा निर्णितः न भवति तादृशेषु स्थलेषु षष्ठी इत्यस्य स्थाने योगा इत्यर्थः कल्पनीयः। सूत्रेषु षष्ठी विभक्तिः स्थाने इति अर्थयुक्ता भवति। स्थाने इति अर्थं वक्ति। यत्र यत्र षष्ठी विभक्तिर्भवति तत्र तत्र स्थाने इति अर्थः तस्य करणीयः इति। उदाहरणम् इको यणचि। अत्र इकः प्रथम षष्ठी विभक्तिः, यण् अचि इति पदविभागः। इकः इति षष्ठी विभक्तेः कोऽपि सम्बन्धविशेषः निर्णितः नास्ति। अतः इकः इत्यस्य अनन्तरं स्थाने इति पदस्य योगः कर्तव्यः। इकः स्थाने यण् स्यात् इति अर्थः। अतः इति अपि इति एकम् उदाहरणम्। इति प्लस् अपि। इति अपि इत्यत्र इति इति तकारस्य अनन्तरम् अकारः, अपि इति आदौ अकारः। अनयोर्मध्ये इकः स्थाने यण् स्यात् कदा? अचि, अच् परे। अतः इकारस्य यकारादेशः भवति। यण् इत्युक्ते यवरल इति प्रत्याहारः। इकारस्य स्थाने यण्, यण् इत्युक्ते यकारः। तेन इति अपि इत्यपि इति भवति। इकारस्य स्थाने यण्, इकारस्य प्रसंगे यण्। यत्र यत्र इकारस्य प्रसंगः भवति तत्र तत्र इकारस्य स्थाने अथवा इकारस्य प्रसंगे इकारं विहाय यकारस्य प्रयोगः कर्तव्यः इति सूत्रार्थः जायते। षष्ठी स्थाने योगः, प्रसंगे इत्यर्थः। इक् प्रसंगे यण् प्रयोक्तव्यः इत्यर्थः। इति अपि अत्र इग्वर्णस्य अनन्तरं यदि अज्वर्णः अस्ति तर्हि इग्वर्णस्य प्रसंगे इग्वर्णं विहाय यण्वर्णस्य प्रयोगः कर्तव्यः इति सूत्रार्थः। इति अपि इत्यपि। एवमेव अस्तेर्भूः इति एकं सूत्रम्। अस् इति धातुर्वर्तते, असभुवि इति धातुः। तस्य भू इति आदेशः भवति कदा इति चेत् आर्धधातुकलकारेषु।
अस्ति स्तः सन्ति असि स्तः स्थ अस्मि स्वः स्मः इति अस्ति। तस्य यदा अस् धातोः सार्वधातुकलकारेषु अस्सिति रूपं, परन्तु यदा तस्य आर्धधातुकप्रत्ययः परे भवति तदा अस् इत्यस्य किं भवति, भू इति रूपम् आयाति। अस्तेः इति अस् शब्द अस् इति धातोः ति प्रत्ययान्तं रूपम् अस्ति इति पदं, तस्य षष्ठी विभक्तिः अस्तेः। तस्य अस्तेः इति षष्ठी विभक्तेः कः अर्थः इति चेत् अस्तेः धातोः स्थाने इत्यर्थः। अस् धातोः स्थाने किं भवति, भू इति आदेशः भवति। कदा भवति, आर्धधातुकप्रत्ययेषु परेषु, लृट् लुङ् इत्यादिषु परेषु। अतः अट् इति अकारः अयम् आगमः, अनन्तरम् अस् इति धातुः, तु इति लुङ्लकारस्य प्रत्ययः। तस्य अस् इत्यस्य स्थाने अथवा अस् इत्यस्य प्रसङ्गे किं भवति, भू इति प्रयोगः कर्तव्यः इति अर्थः। षष्ठी स्थाने योगः, स्थानं प्रसङ्गः, अस्थाने अथवा अस् इति धातोः प्रसङ्गे भू इति आदेशः भवति, भू इति प्रयोक्तव्यः। तेन लुङ्लकारे अस् धातोः लुङ्लकारे किं भवति, अभूत् इति रूपम् इति इदम् उदाहरणम्। अस् इत्यस्य स्थाने अथवा अस् इति प्रसङ्गे भू इति आदेशः प्रयोक्तव्यः अथवा भू इति शब्दस्य प्रयोगः कर्तव्यः इति। अस्तेर्भूः इति। एवमेव अन्यदेकम् उदाहरणं मेर्निः। मेर्निः इत्यत्र किं भवति, लोट्लकारस्य उत्तमपुरुषस्य एकवचनस्य मी इत्यस्य स्थाने नी इति आदेशो भवति अथवा मी इत्यस्य प्रसङ्गे नी इति आदेशः भवति, नी इति प्रयोक्तव्यः इति। एवं च भू इति धातुः तस्य गुणे कृते भव आमि भवामि इति लट्लकारे एवं भवति। उत्तमपुरुषस्य एकवचनं भवति भवतः भवन्ति भवसि भवथः भवथ भवामि। एवं भवामि इति मी इत्यस्य लोट्लकारे किं भवति, मी इत्यस्य स्थाने नी इति भवति। मी प्रसङ्गे नी प्रयोक्तव्यः इति। मी इति मी इत्यस्य स्थाने नी भवति, तेन भवानी इति रूपम्। षष्ठी विभक्तिर् यत्र यत्र भवति तत्र यत्र अनिर्धारित सम्बन्धविशेषः भवति, इत्युक्ते सम्बन्धविशेषस्य सम्यक् ज्ञानं यदा न भवति तत्र तत्र षष्ठी विभक्तेः प्रसङ्गे स्थाने इति अर्थः कर्तव्यः। इक् प्रसङ्गे, मी प्रसङ्गे, अस् प्रसङ्गे भू प्रयोक्तव्यः, यण् प्रयोक्तव्यः, नी इति प्रयोक्तव्यः इति एवं कृत्वा। एवमेव अतो भिस् ऐस्, भिस ऐस् इति सूत्रम्, सप्तमाध्यायस्य प्रथमपादस्य अष्टमं सूत्रमिदम्। अत्र अकारान्तात् अङ्गाद् उत्तरस्य भिसः स्थाने, भिस् इत्यस्य स्थाने किं भवति, ऐस् इति आदेशो भवति। उदाहरणार्थं राम तृतीया विभक्तिः भिस्, तस्य स्थाने ऐस् इति आदेशः। भिस् इत्यस्य प्रसङ्गे ऐस् इति प्रयोक्तव्यः, तेन राम ऐस् रामैः इति रूपं, रामैस् रामैः इति रूपं भवति। अस्तु, तस्मादिति उत्तरस्य तस्मिन् क्षम्यतां तस्मिन् इति निर्दिष्टे पूर्वस्य इति एकं सूत्रम्। इदमपि परिभाषा सूत्रम्। इदानीं षष्ठी विभक्तेः कः अर्थः अस्मिन् शास्त्रे इति अस्माभिः ज्ञातं। यत्र यत्र षष्ठी विभक्तिर्भवति तत्र षष्ठी स्थाने तस्य प्रयोगे तस्य प्रसङ्गे इति अर्थः। इदानीं यत्र यत्र सप्तमी विभक्तिर्भवति तत्र का व्यवस्था अथवा कः अर्थः सप्तमी विभक्तेः इति चेत् सूत्रकारः वदति अस्मिन् शास्त्रे लोके सप्तमी विभक्तेः अर्थः भिन्नः। गृहेषु गृहे रामः वसति, रामः वने वसति इत्यत्र आधार आधेयः तत्र सप्तम्या विभक्त्या अर्थः उच्यते। परन्तु अस्मिन् शास्त्रे यत्र यत्र सप्तमी विभक्तिर्भवति तत्र तस्मिन् इति निर्दिष्टे पूर्वस्य इति सूत्रम् अस्ति इति मन्तव्यम्। आदौ तावत् पदविभागं कुर्मः। तस्मिन् इति एकं पदम्, इति तस्मिन् इति इति द्वितीयं पदम्, निर्दिष्टे इति तृतीयं पदम्, तस्मिन् इति निर्दिष्टे पूर्वस्य इति चतुर्थं पदम्। तस्मिन् इति निर्दिष्टे
पूर्वस्य अग्रे का विभक्तिः तस्मिन् सप्तमी विभक्तिः एकवचनम् इति तु अव्ययम् निर्दिष्टे अत्रापि सप्तमी विभक्तिः एकवचनं पूर्वस्य इति षष्ठी विभक्तेः एकवचनम् इदानीं सूत्रार्थः कथमस्ति यत्र यत्र इदम् एकम् अस्माभिः भाषा यत्र प्रयोगः यैः क्रियते सर्वैः अस्माभिः इदं ध्येयम् अथवा इदम् अवधेयं किमिति चेत् यत्र यत्र इति शब्दस्य प्रयोगः भवति तत्र तत्र अर्थस्य व्यत्यासः भवति इत्युक्ते रामः वदति रामः किं वदति रामः अहं वनं गच्छामि इति वदति रामः अहं वनं गच्छामि इति वदति यत्र इति पदेन इति पदस्य प्रयोगे सति एतत् पूर्णं कस्य वचनमिदम् इति चेत् रामस्य वचनम् अहं वनं गच्छामि इति रामः वदति एवं च इति शब्दस्य प्रयोगे सति किं भवति शब्दस्य अर्थः परित्यक्तो भवति शब्दस्य स्वरूपं ग्रहणं कर्तव्यं यत्र यत्र गौः इत्युक्ते कस्य भानं भवति गौः इत्युक्ते गोपदार्थस्य ज्ञानं भवति यत्र बुद्धौ तावत् गोरूपस्य तत्र भानं भवति बुद्धौ तस्य प्रयोगः शब्दप्रयोगेण सति परन्तु यदा इति शब्दस्य प्रयोगः भवति तदा गौः इति अत्र गकारः औकारः विसर्गः इति एवं शब्दस्य ज्ञानं भवति अस्मिन् शास्त्रे तावत् यत्र यत्र इति शब्दं भवति तत्र तत्र अर्थस्य ग्रहणं भवति अन्यदा शब्दस्य शब्दस्य एव ग्रहणं कर्तव्यम् इति नियमः वर्तते अतः तस्मिन् इति इत्युक्ते यत्र यत्र तस्मिन् इत्युक्ते सप्तमी विभक्तिः यत्र यत्र सप्तमी विभक्तिः इति श्रवणं सूत्रेषु सप्तम्यन्तं पदं यत्र भवति तस्मिन् इति निर्दिष्टे इत्युक्ते सप्तम्यन्तेन निर्देशः यत्र भवति तत्र अथवा तस्मिन् सन्दर्भे उक्ते निर्देशे सति किं भवति तस्य अव्यवहितस्य पूर्वस्य भवति पूर्वस्य अत्र षष्ठी विभक्तेः कः अर्थः स्थाने पूर्वस्य स्थाने यत्र यत्र सप्तमी विभक्तिर्भवति सूत्रे निर्देशः सप्तमी विभक्त्यन्तेन सूत्र निर्देशः भवति पदानां निर्देशः भवति तदा तस्मात् पूर्वं यदस्ति तस्य स्थाने कार्यं भवति इति अर्थः करणीयः अन्वयः कथं तस्मिन् इति निर्दिष्टे यदा यदा सप्तम्यन्तेन निर्देशः भवति तदा तस्मिन् सन्दर्भे पूर्वस्य कार्यं भवति तस्मात् पूर्वस्य यत्र सप्तमी विभक्तिरस्ति तस्मात् पूर्वस्य कार्यं भवति तस्मात् पूर्वं बहु दूरमस्ति वा इति चेत् अव्यवहितस्य पूर्वस्य व्यवधानरहितस्य जस्ट अनन्तरं उसके तुरंत बाद इति अर्थः अव्यवहितस्य पूर्वस्य अथवा व्यवधानरहितस्य पूर्वस्य कार्यं भवति पूर्वस्य इत्यत्र षष्ठी विभक्तिः पूर्वस्य स्थाने कार्यं भवति इत्यर्थः सूत्रार्थः इदानीं सूत्रेषु उक्ते सप्तम्यन्ते पदे सति यत्र सूत्रेषु सप्तम्यन्तं पदं श्रूयते तर्हि तत्र कार्यं कुत्र भवति इति चेत् तस्मात् पूर्वस्य कस्य इति चेत् अव्यवहितपूर्वस्य कार्यं भवति इति सूत्रार्थः यत्र यत्र सप्तमी विभक्तिः तत्र तत्र तस्मात् पूर्वं कार्यं भवति इति अर्थः मनसि भवेत् यत्र यत्र सप्तमी विभक्तेः श्रवणं भवति तत्र तस्मात् पूर्वस्य कार्यं भवति इति अर्थः करणीयः अस्माभिः इदानीम् अस्य उदाहरणमेकं पश्यामः इको यणचि अत्र पदविभागः किमस्ति इकः यण् अचि अस्ति वा इकः यण् अचि अचि इति पदं कीदृशमस्ति सप्तम्यन्तं पदम् अतः इकः स्थाने यण् स्यात् अचि अचि इत्यस्य तस्मिन् इति निर्दिष्टे पूर्वं भवति पूर्वस्य कार्यं भवति इति चेत् अज्वर्णः कुत्र स्यात् इक्वर्णात् अनन्तरं स्यात् अतः अचि परे इति अर्थः वर्णितः अचा व्यवधानरहितस्य पूर्वस्य इकः स्थाने यण् स्यात् इत्युक्ते अत्र पश्यन्तु इति इत्यत्र इकारः अन्तिमः इकारः आदौ अपि एकः इकारः तकारस्य अनन्तरम् एकः इकारः वर्तते
अनन्तरम् इदानीम् अत्र अपि इति एकं पदम्। अत्र आदिमः वर्णः अकारः, अज् वर्णः। अचि परे अव्यवहितस्य पूर्वस्य इकः स्थाने किं भवति? यण् भवति। इत इ अपि एवं स्थिते अकारस्य व्यवधानरहितपूर्वत्वं कस्य अस्ति इति चेत् इकारस्य अस्ति। अकारात् पूर्वम् इकारः, अकारात् पूर्वम् अत्रापि इकारः वर्तते, परन्तु अत्र व्यवधानम् अस्ति अस्य तकारस्य अस्य इकारस्य च। अकारात् पूर्वम् अन्येपि वर्णाः सन्ति, परन्तु अव्यवहितपूर्वः वर्णः इकार एव, अयम् इकार एव। अन्यः अपि इकारः वर्तते, परन्तु अव्यवहितः नास्ति, अत्र व्यवधानम् अस्ति। इकारस्य एकं व्यवधानं, तकारस्य व्यवधानम्, अनन्तरम् इकारः। अतः अस्य इकारस्य आदेशः न भवति, अपि तु साक्षात् विद्यमानस्य इकारस्य किं भवति? यण् आदेशः भवति। इकार अकारयोर्मध्ये अन्यः वर्णः नास्ति। अत्र वर्णः इकारः, अच् वर्णः अकारः, अनयोर्मध्ये कोऽपि अन्यः वर्णः नास्ति। अतः अव्यवहितस्य पूर्वस्य अचि परे, अज्वर्णे परे अव्यवहितस्य पूर्वस्य इकः किं भवति? यण् भवति। यणादेश, इकारस्य य इति आदेशः। इत् इ इत्यस्य स्थाने य अकारः एवम् अपि, इत्यपि इति रूपं भवति। अवगतं वा? इत्यपि। एवं च तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रम् अत्र परिसमाप्तं भवति। इदानीं दृश्यते वा? अत्र दृश्यते। हा, इदानीं रेकमेण्डेड् बुक्स् फार् दि कोर्स्। अत्र अस्मिन् पाठे किं पुस्तकं स्यात् अस्माभिः, अथवा अस्माकं पार्श्वे इदं पुस्तकं स्यात्, किं पुस्तकं स्यात् इति बहूनां चर्चा आसीत्। अतः अस्माभिः एतेषां रेकमेण्डेशन् कृतं। कं पश्यन्तु। This course deal with simple meanings of Ashtadhyayi sutras based on the Ashtadhyayi itself. So all students are expected to have a copy of the plain. महोदय, स्लैड् तत्र अग्रे न सरति। न सरति वा? नैव, नाम स्लैड् शो कृतं चेत् तस्य न दृश्यते। स्लैड् शो केवलं रेकमेण्डेड् बुक्स् फार् दि कोर्स् इति आदिम स्लैड् एव दृश्यते। ओ एवं वा? कुतः? अधुना दृश्यते। इदानीं दृश्यते वा? आम्। हा, यतोहि अस्मिन् पाठे सूत्राणां सरलतया अध्ययनं कथं कर्तव्यं, गम्भीराध्ययनं तु भवति अग्रे, भविष्यति अग्रे, परन्तु अत्र कोर्स् मध्ये किमस्ति इति चेत् सरलार्थः, सूत्रस्य प्रवेशार्थं यः सरलः अर्थः ग्राह्यः तस्य व्याख्यानं करिष्यते अत्र। अतः अत्र किं पुस्तकं स्वीकरणीयम् इति चेत् अष्टाध्यायीपुस्तकमेव भवतु, यत्र केवलं सूत्राणां पाठः अस्ति, तस्य ग्रहणम् अस्तु। अष्टाध्यायी इति यदा सर्च् क्रियते गूगल् मध्ये वा अन्यत्र वा, तत्र बहूनां पुस्तकानां तत्र लिस्ट् अस्ति, पट्टि, परन्तु तत्र व्याख्यानरूपमपि अस्ति। तत्र व्याख्यानस्य अत्र अपेक्षा नास्ति। अतः भवन्तः सर्वे केवलम् अष्टाध्यायी सूत्रपाठः यत्र अस्ति, केवलं सूत्राणां पाठः यत्र अस्ति, तत् पुस्तकं स्वीकुर्वन्तु। अन्यच्च निरीक्षापि एवमेव वर्तते, यत्र प्लेन् कापी अष्टाध्यायी, प्लेन् कापी ऑफ प्लेन् अष्टाध्यायी सूत्रपाठ विद्यं ड्यूरिंग द क्लास। सर्वे भवन्तः अत्र अष्टाध्यायी पुस्तकं स्वीकृत्य उपविशन्तु। अष्टाध्यायी पुस्तकम् अस्ति अन्यत्र दूरे इति मा भवतु। पार्श्वे मुखे तावत् अष्टाध्यायी पुस्तकं स्वीकृत्य उपविशन्तु। सर्वेषां कृते इदं पुस्तकं स्यात् इति। अतः एतानि सूत्राणि अस्माभिः अनुमोद्यन्ते। इदम् एकं पुस्तकम् अस्ति, अष्टाध्यायी पुस्तकम्। अस्य फ्रंट पेज इदपि अस्ति तत्र। एतत् सर्वं कुत्र कुत्र लभ्यते इति सर्वम् अत्र चौखम्बा प्रकाशनम्। अत्र डेट् 2017 पब्लिकेशन् डेट् अस्ति। चौखम्बा सुरभारती प्रकाशनं वाराणसी, अतः लभ्यते। मन्ये इदं तावत् ऑनलाइन मध्ये क्रेतुं शक्यते इति मन्ये।
त्रिषु स्थलेषु अस्य प्राप्तिर्वर्तते। अतः इदमेकं पुस्तकम्। अन्यच्च पाणिनीयः अष्टाध्यायी सूत्रपाठः इति चोखम्बा कृष्णदास अकाडेमीतः इदमपि सूत्रम् औट् आफ् स्टाक् इति कुत्र स्टाक् मध्ये नास्ति इति, परन्तु यदि बुक् स्टोर् मध्ये लभ्यते चेत् तर्हि कृपया गत्वा स्वीकुर्वन्तु। इदमेकं सूत्रं चौखम्बा प्रकाशनमेव इदमपि। अष्टाध्यायी सूत्रपाठः इति तत्र रमाशङ्करमिश्रा इति अनेन कृतं वर्तते। इदं तत्र पुस्तकरूपेण वा भवतु अथवा PDF रूपेण वा भवतु, इदमत्र लभ्यते आर्कैव् मध्ये। तत्रापि अत्र लिङ्क् अपि दत्तमस्ति, तम् अनुसृत्य तत्र अस्य डौन्लोड् कर्तुं शक्नुवन्ति भवतु। अग्रे बेङ्गलूरु मध्ये यदि सन्ति तर्हि इदं स्थानं पुस्तकगृहं पुस्तकालयं यत्र बहूनां पुस्तकानां लाभः अत्र अस्ति। वन्दना बुक् हौस् इति एकम्, अन्यत् वेदान्ता बुक् हौस् इति अपरम्। अत्र समयः अपि तत्र वर्तते, कदा भवति कदा नास्ति इति। अत्र पुस्तकापणे वेदान्ता बुक् हौस् वन्दना बुक् हौस् अनयोर्मध्ये तत्र पुस्तकानां लाभः भवति, गत्वा स्वीकर्तुं शक्नुवन्ति। यदि भवतां पार्श्वे इदानीम् अस्ति पुस्तकम् अस्ति चेत्, तत्र अनुवृत्तेः दर्शनं नास्ति इति चेत् कृपया यदा यदा अत्र प्रदर्शनं भवति, अनुवृत्तेः प्रदर्शनं भवति, तम् अनुसृत्य तं दृष्ट्वा तत्र मार्क् कुर्वन्तु। तदपि कर्तुं शक्यते। मया इदानीम् अनुवृत्तिः स्यात् इति उक्तम् इति कारणेन नूतनस्य पुस्तकस्य क्रयणं कर्तव्यम् इति नियमः नास्ति। यत् पुस्तकं भवतां समीपे अस्ति, यदि तस्मिन् अनुवृत्तेः प्रदर्शनं नास्ति चेत् कृपया यदा पाठः भवति तदा दृष्ट्वा अत्र अनुवृत्तेः मार्क् कर्तुं शक्नुवन्ति भवन्तः। इफ् यू आल्रेडी possess any other editions of the अष्टाध्यायी सूत्रपाठः, you can continue to use them. तत्र निर्बन्धः नास्ति, न तदा तस्य पुस्तकस्य उद्घाटनं मा कुर्वन्तु इति नाहं वदामि। परन्तु यदि तत्र अनुवृत्तेः प्रदर्शनं नास्ति चेत् कृपया यदा यदा पाठः प्रचलति तदा तदा तस्य अनुवृत्तेः मार्क् करणं कर्तुं शक्नुवन्ति। अस्तु, अस्य पाठस्य अनन्तरं एतेषां सर्वेषां स्लैड् एतेषाम् लाभः तत्र अस्ति, उपलभ्यते। will also be available in the course page if you for your reference. नाम इदानीं यद् प्रदर्शितं पुस्तकानाम् अत्र लाभः अस्ति इति ते तत्र उपलभ्यन्ते। अस्तु, इदमस्ति। We do not recommend any books for अष्टाध्यायी with detailed commentary. इत्युक्ते तत्र विस्तृतं यत् भाष्यमस्ति अथवा विस्तृतं व्याख्यानं यस्मिन् पुस्तके अस्ति तत् पुस्तकम् अस्माभिः न अनुमोद्यन्ते। तस्य अनुमोदनं वयं न कुर्मः। यत्र केवलम् अत्र यतोहि इदम् अथवा इयं कक्षा तावत् सरलार्थस्य अथवा सूत्रार्थप्रवेशः, सूत्रार्थे प्रविष्टे सति गम्भीरार्थस्य दर्शनं कर्तुम् अग्रे भविष्यति तेषां पुस्तकानाम् उपयोगः। परन्तु अत्र तावत् स्टडी मेटीरियल् रूपेण तस्य पुस्तकस्य ग्रहणं, यत्र व्याख्यानं सुदीर्घं व्याख्यानं यस्य सूत्रस्य अस्ति तत् पुस्तकम् अत्र कृपया मा गृह्णन्तु। अस्मिन् कक्षायाम् अस्यां कक्षायाम् अस्य उपयोगः नास्ति। तर्हि यदि तेषाम् अवलोकनं कुर्वन्ति तर्हि जिज्ञासा अथवा शङ्का जागर्ति, शङ्काः अधिकाः भवन्ति, तर्हि कन्फ्यूषन् एव भवति। अतः तद् मास्तु इति अस्माकम् अनुमोदनं भवति। You can also use the website ashtadhyayi.com for the sutras if you wish, but detailed explanation of sutras given there will not be covered here. अत्र ashtadhyayi.com इति एकम् ऐप् वर्तते अथवा तस्य वेब्सैट् अपि अस्ति तत्र, परन्तु तत्र सूत्राणां व्याख्यानं यद् दत्तं विस्तरेण व्याख्यानं तस्य अत्र पाठः नास्ति, तत्र सरलार्थस्यैव व्याख्यानम् अत्र क्रियते। अस्तु, यदि प्रष्टव्यं किमपि अस्ति वा? तत्र समयः अतीतः, भवतु।
चिन्ता नास्ति। द्वितीयप्रश्नानां तत्र अवकाशः अस्ति इति मन्ये। अमोघः द्विप्रश्नानां स्वीकर्तुं स्वीकर्तुं शक्यते। यदि अधिकाः प्रश्नाः सन्ति तर्हि कृपया अत्र मेल् कुर्वन्तु। कृपया मेल् कर्तुं शक्नुवन्ति। अस्तु, यः कोऽपि पृच्छति वा? महोदय चाट् मध्ये केचन प्रश्नाः सन्ति। तद् पश्यामि। उत्तरं दातुं शक्यते। एण्ड् आफ् द क्लास्। अस्तु, इदानीं दृष्टमस्माभिः। अव्यवहितवर्णः नाम यः वर्णः अथवा वर्णस्य अन्येन वर्णेन सह मध्ये कश्चन विजातीयः वर्णः यदि अस्ति तर्हि व्यवहितः। विजातीयः यदा भवति इत्युक्ते व्यवधानम् अब्स्टकल इति, यत्र तत्र कोई दूसरे वर्ण के साथ अथवा एक अकार है, दूसरा यहाँ पर दूसरा अकार है, इन दोनों के बीच में जो कोई विजाति आ जाए तो उसको हम व्यवहित कहते हैं, व्यवधान कहते हैं, अब्स्टकल इति अर्थः। अव्यवहितः स्यात्, व्यवधानरहितं स्यात्, तत्र मध्ये किमपि अन्यत् न स्यात् इति। आर्धधातुके विषयसप्तमी, सत्यं सत्यं, विषयसप्तमी इति अस्ति तत्र। आर्धधातुके इति तत्र यदा उदाहरणम् अस्माभिः प्रदर्शितं तत्र विषयसप्तमी अस्ति, सत्यं। रमासु, रमा प्लस् सुप्, रामः कथं, रामः न भवति, रामसुप् इति वा? रामेषु इति भवति। तत्र किम् अन्यत् सूत्रमस्ति, रामेषु। यदि भवन्तः सर्वे एकेन पृष्टम्, आर् वि सपोज् टु लर्न् बै हार्ट् टुडेस् लेसन्? यदि तथा कुर्वन्ति, समयः अस्ति चेत् अवश्यं कुर्वन्तु। सम्पूर्णं व्याख्यानम् अपि यद्यद् मया उक्तं तत् सर्वं कण्ठस्थीकरणम् इति नास्ति, परन्तु सूत्रार्थस्य अत्रापि सूत्रार्थस्य कण्ठस्थीकरणे अस्माकम् आग्रहः नास्ति, सूत्राणां कण्ठस्थीकरणे तावत् आग्रहमस्ति। सूत्राणां कण्ठस्थीकरणं कुर्वन्तु, यथा यथा समयः भवति तदा तदा सूत्राणां कण्ठस्थीकरणं कुर्वन्तु। यथा अष्टाध्यायी मध्ये सूत्राणां पाठः वर्तते, तेनैव क्रमेण सूत्राणां कण्ठस्थीकरणं कुर्वन्तु, तदुपयोगाय भवति। अत्र इदानीं तावत् सूत्रार्थस्य प्रवेशः कृतः, इदानीं तावत् अस्माभिः क्रमशः सूत्राणां पाठः नैव आरब्धः। अष्टाध्यायी प्रथमपादस्य प्रथमसूत्रं वृद्धिरादेच् इति यदा आरभ्यते तदा प्रभृति भवन्तः सर्वे तस्य कण्ठस्थीकरणं कुर्वन्तु, तद् उपयोगाय भवति। सूत्राणां कण्ठस्थीकरणं कुर्वन्तु इति। अस्तु, अन्यत् किमपि अस्ति वा? अचिपरे, ओके। वाट् इस् परे मीनिंग? लाइक अचिपरे, अच् यदा परः भवति, अज्वर्णः यदा परः भवति तस्मिन् परे, परः नाम अन्ते, नेक्स्ट इति। इग्वर्णः तस्य अनन्तरम् अच्, अयम् अज्वर्णः कथमस्ति इति चेत् इग्वर्णस्य परम् अस्ति, इग्वर्णस्य अनन्तरम् अस्ति, तस्मिन् परे पूर्वस्य इकः इति अचिपरे इत्यस्य अर्थः। यस्मात् परः तस्मिन् परे, तस्मिन् परे सति इति अर्थः, उसके परे रहते हुए पूर्व को इति अर्थः। अस्तु, अस्तु, इदानीं तावत् सूत्राणां क्रमः नारब्धः। माधवी इति एका महोदय, अष्टाध्यायी सूत्रक्रमानुसारं पाठयन्ति वा? नो चेत् अध्यायस्य सूत्राणि इत्युक्ते कः क्रमः अनुसरन्ति? न, सूत्राणां यथाक्रमं पाठः भवति,
परन्तु आदौ तस्य उपयोगार्थं तस्य सूत्रस्य प्रवेशार्थं कश्चन अन्यानि सूत्राणि उपयुज्यन्ते। तेषां सूत्राणां पाठः आदौ क्रियते, अनन्तरं तावत् सूत्रस्य क्रमः यः अस्ति वृद्धिरादे चतेङ्गुणः एको गुणवृद्धिः इति तद्रूपमेव आरभ्यते। अस्तु, मन्ये सर्वेषां आर्धधातुकं नाम किं तस्य ज्ञानमग्रे भविष्यति, चिन्ता मास्तु, इदानीं मास्तु। अस्तु अस्तु, सर्वेभ्यः धन्यवादाः। पुनः कक्षा भविष्यति श्वः, मिलामः। सर्वेभ्यः राम राम, नमस्काराः, धन्यवादाः। प्रष्टव्यानि सन्ति चेत् कृपया तत्र ईमेल् कृत्वा प्रेषयन्तु। धन्यवादाः।